सर्वोपार्भाजिने पुष्पाक्षतान् समर्पयामि गन्धद्वारान्दराकर्षान् नित्यपश्चाङ्गरेषणी ईश्वरेकं सर्वभूतानां तामेह भक्तये श्रियं दिव्यश्री चन्दनं समर्पयामि हरित्रन्दनगानेकं दोरे कल्याणराजनी सौभाग्यवर्धनं दल्यं ददामि हरिवल्लभे हरिप्रियायै नमः हरिद्राचूर्णं समर्पयामि कुङ्कुमं शालमण्डलीं सर्वदा मङ्गलप्रभं मयानीदं महादेवी तुभ्यं दास्यामि सुन्दरे मङ्गलादेव्यै नमः इति कुङ्कुमविलोकनं परिकल्पयामि अदपुष्पैः अक्षरे पूजयामि नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदाक्षराय नमः तारसिंहाय नमः अक्षदाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णवर्धन्मने नमो नमः ओम श्रीकृष्णाय नमः ओम कमलानाथाय नमः वासुदेवाय नमः सनातनाय नमः वासुदेवात्मजाय नमः पुण्याय नमः ओम लीलामानसविग्रहाय नमः ओम श्रीवत्सकौस्तुभधराय नमः ओम यशोदावत्सलाय नमः ओम हरये नमः ओम चतुर्भ्रातचक्रासिकदाशङ्कयुधाय नमः ओम देवकीनन्दनाय नमः ओम श्रीशाय नमः ओम नन्दगोपप्रियात्मजाय नमः ओम यमुनादेकसंहारिणे नमः ओम बलभद्रप्रियानुजाय नमः ओम बोधनाजीवितहराय नमः ओम शङ्करासुरभञ्जनाय नमः ओम नन्दप्रजनानन्दने नमः ओम सच्चिदानन्दविग्रहाय नमः ओम नवदीतवलिप्ताङ्गाय नमः ओम नवनीतनगाय नमः ओम ननगाय नमः ओम नवनीतहारिणे नमः ओम पशुकुन्दप्रसादकाय नमः ओम षोडशश्रीसहस्रेशाय नमः ओम द्रवञ्जने नमः ओम मधुराकृतये नमः ओम शुक्रवारामृताभ्यन्तवे नमः ओम गोविन्दाय नमः ओम योगिनाम्पतये नमः ओम वातवत्सारावातचराय नमः ओम अनन्ताय नमः ओम भेदकासुरभञ्जनाय नमः ओम त्रिवेकृतोत्रावृताय नमः यमलार्चनभञ्जनाय नमः ओम भक्तालभैत्रे नमः गोपगोपीश्वराय नमः ओम योगिने नमः ओम गौरीसूर्यसमप्रभाय नमः ओम नीलापतये नमः ओम वरञ्ज्योतिषे नमः यादवेन्द्राय नमः यदोत्तहाय नमः ओम वनमालिने नमः ओम वेदवासुते नमः ओम पारिजातवाहनाय नमः ओम गोवर्धनाचराभद्रे नमः ओम गोपालाय नमः सर्वबालकाय नमः ओम गजाय नमः ओम निरञ्जनाय नमः ओम कामजनकाय नमः ओम गजराजनाय नमः ओम मदभ्ये नमः ओम मथुरानाथाय मलने नमः ओम वृन्दावनान्तसञ्चारिणे नमः ओम तुलसीरामभूषणाय नमः ओम स्यमन्तकमणिहर्त्रे नमः नरनारायणात्मजाय नमः ओम गुप्तकृष्णाम्बरधराय नमः ओम मायने नमः ओम परमपुरुषाय नमः ओम वृष्टिकासुरचाणूरमल्लयुधशारदाराय नमः ओम नरकान्तकाय नमः ओम अनादिब्रह्मचारिणे नमः ओम कृष्णाव्यसनकर्षकाय नमः ओम शिशुपालसरक्षेत्रे नमः ओम दुर्गा ओम दुष्टये नमः ओम भीष्मयुक्तप्रदायकाय नमः ओम जगद्गुरवे नमः ओम जगन्नाथाय नमः ओम वरुणाद्विशारदाय नमः ओम वृषभासनविध्वंसकारिणे नमः ओम बाणासुरान्तकाय नमः ओम तिष्ठरप्रतिष्ठिकायत्रे नमः ओम भगवतीपरिवसन्तकाय नमः ओम पार्थसारथये नमः अव्यक्ताय नमः ओम श्रीकामलहागभ्ये नमः ओम कालीयभन्नानित्यरञ्जितश्रीपुराङ्कुराय नमः ओम दामोदराय नमः ओम यज्ञभक्त्रे नमः ओम दानवेन्द्रविनाशकाय नमः ओम नारायणाय नमः ओम परब्रह्मणे नमः ओम बन्धनाशनवाहनाय नमः ओम जगत्क्रीडासनाशक्तिगोपीवस्त्रापहारकाय नमः ओम विद्युश्लोकाय नमः ओम तीर्थपादाय नमः ओम वेदवेद्याय नमः ओम प्रजापतये नमः सर्वतीर्थात्मकाय नमः ओम सर्वग्रहरूपिणे नमः ओम श्रीवरात्तराय नमः ओम श्रीकृष्णपरब्रह्मणे नमो नमः नानाविध हरिमलभद्रमन्त्रपुष्पाक्षरान् समर्पयामि ओम श्रीकृष्णाय नमः ओम महाभराय नमः ओम मुखसिंहाय नमः ओम महादेवाय नमः ओम शम्भुजाय नमः ओम उग्ररोचनाय नमः ओम रौद्राय नमः ओम सर्वोत्तराय नमः ओम शिवने नमः ओम योगलोकानन्दाय नमः ओम त्रिविक्रमाय नमः ओम हरजे नमः ओम गौरालयाय नमः ओम गौराहराय देवर्थाय नमः ओम पाञ्चजन्याय नमः ओम परब्रह्मणे नमः ओम अघोराजापदाय नमः
సదాశివాయ నమః హిరణ్యకశిద్ధం శనే నమః ధైర్యవతరాయ నమః గుణప్రదాయ నమః బలభద్రాయ నమః సుభద్రకాయ నమః కరళాయ నమః వికలాయ నమః వికర్త్రే నమః సర్వకృతకాయ నమః సుషమానాయ నమః తులాగాత్రే నమః ఈశానాయ నమః సర్వేశ్వరాయ నమః విభవే నమః భైరవాధంభరాయ నమః దివ్యాయ నమః అచ్యుతాయ నమః ఓం కలిమాధవాయ నమః అదోక్షయాయ నమః అక్షరాయ నమః శర్వాయ నమః వనమాలినే నమః వరప్రదాయ నమః విశ్వంభరాయ నమః అద్భుతాయ నమః భవ్యాయ నమః శ్రీ విష్ణవే నమః పురుషోత్తమాయ నమః అనఘహస్తాయ నమః నఖహస్తాయ నమః సోమజ్యోతిషే నమః సర్వేశ్వరాయ నమః సర్వసిద్ధిప్రదాయకాయ నమః వజ్రదంష్ట్రాయ నమః వజ్రనకాయ నమః మహానందాయ నమః పరమానందాయ నమః ఓం పరాత్పరాయ నమః ఓం సర్వమంత్రకరూపాయ నమః సర్వయంత్ర విధారణాయ నమః సర్వయంత్రాత్మకాయ నమః అవ్యక్తాయ నమః సువ్యక్తాయ నమః భక్తవత్సలాయ నమః వైశాఖ శుక్ల భూతోత్తమస్తరాయ నమః శరణాగత వత్సలాయ నమః ఉదార కీర్తనే నమః పుణ్యాత్మనే నమః మహాత్మనే నమః చండ విక్రమాయ నమః వేదగ్రంథ పూజాయ నమః మహాత్మయాయ నమః ఆదివాసినాః పూతా బ్రహ్మపవిత్రేణ పూతా సూర్యశ్చ రశ్మిభిః Thank you.